नमस्सर्वेभ्यः। अद्य प्रौढमनोरमायाः हल्सन्धिप्रकरणे चतुर्थः पाठः। आगस्ट् मासस्य 9 दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। ध्यायन् ध्यायन् परं ब्रह्मस्मारं स्मारं गुरोर्गिरः सिद्धान्तकौमुदी व्याख्यां कुर्मः प्रौढमनोरमाम्। हल्सन्धिप्रकरणे गतवर्गे त्रीणि सूत्राणि अधीतानि। नमो ह्रस्वादचि गमुन्नित्यं मुमुडागम विधायकं सूत्रं। तत्र गमुट् इत्यत्र टित्वमस्ति। ngम् इत्यस्मात् प्रत्याहारात् टित्वं क्रियते, किन्तु प्रत्याहारात् टित्वे तत्र समुदायः, प्रत्याहारः नाम ङ ण इति त्रयाणां वर्णानां समुदायः। समुदायस्य टित्वम् अप्रयोजकं, तेन किमपि साधयितुं न शक्नुमः। अतः संज्ञायां कृतं टित्वं सामर्थ्यात् संज्ञिभिः सम्बध्यते। व्यर्थं स्यात् तस्य सामर्थ्यात् संज्ञिभिः पृथक् सम्बध्यते। अत एव ङुट् णुत् नुट् इति त्रयः आगमाः सर्वेऽपि टितः आद्यवयवाः इति निश्चीयते। ततश्च नित्यम् इत्यस्ति। नमो ह्रस्वादचि गमुन् नित्यं। नित्यग्रहणं किमर्थम् इति दृष्ट्वा स्पष्टार्थमेव। यतोहि पूर्वमपि कश्चन विकल्पः अस्ति, परत्रापि विकल्पः अस्ति। उभयोः विकल्पयोः मध्ये स्थितत्वात् तत् नित्यमेव इति अवगम्यते. So it can be inferred that anything between two vikalpas is nitya. Otherwise it would have been included under one of the vikalpas. अतः नित्यग्रहणं स्पष्टार्थमेव नावश्यकम् इति दीक्षितानां मतम्। ङमुट् इत्यत्र टित्वं टित्वात् आद्यवयवः। ङमन्तं यत् पदं ह्रस्वात् परः योङं तदन्तं यत् पदं तस्मात् परस्य अचः आगमः इति निश्चीयते। किमर्थं परादित्वं? यतोहि यद्यपि सः क्षम्यतां, ङमः आद्यवयवः, ङमः ङमुट् आगमः। So it comes to the beginning of the ngam letter. तेन किं प्रयोजनम् इति पृष्टे कुर्वन्नास्ते इत्यत्र नत्वनिषेधः प्रयोजनं। कुर्वन् इत्यस्ति, तत्र नकारः पदान्ते अस्ति। रेफं निमित्तीकृत्य नकारस्य णत्वं कुतो न भवति इति पृष्टे पदान्तस्य इति निषेधः। पदान्ते विद्यमानस्य नकारस्य णत्वं न भवति इति निश्चीयते। क्षम्यतां, just a second. So what does he say exactly? Does somebody remember the exact meaning of Namo Hraswadachi Gamun Nityam given in the Siddhanta Kaumudi? I think it was I think I didn't include it in this. So what I told first was correct. So
ह्रस्वात् परः यहाङ्गम् तदन्तं यत् पदं तस्मात् परस्य अचः नित्यं गमुडागमः. सो अचः एव गमुडागमविधानं. सत्यं. सो रैट्. कुर्वन् आस्ते इति स्थिते what happened? अचः आगमः गमुट् आगमः. Yes, Muttulakshmi. Yeah, I was trying to tell you the. Yeah, thank you. Vritti for. Yeah. So achaha eva gamudagamaha. So that is why when we have kurvan ityatra nakaraha itopi padante eva asti padantatvat nattu nishedhah. यदि पूर्वस्य अन्तः अर्थात् ngamaः ngamuk iti kit agamah syat, if it were to be added to kurvan, that is the ngam itself, then one of the nakaras is not padanta, right? Only one nakara is padanta, whereas the other is not padanta. So not being padanta, tatra natvam syat. Natve sati shtutvena aparasyapi nakarasyapi natvam bhavati iti phalati. अतः तदेव परादित्वे प्रयोजनम्. एतच्च यथोद्देशपक्षे एव. यतः कार्यकालपक्षे बहिरङ्गत्वादसिद्धत्वमिति आश्रीयते. यथोद्देशपक्षे परादित्वस्य प्रयोजनं भवति कुर्वन्नास्ते इत्यत्र नत्व निषेधः. ततः परमदण्डिनौ इत्यत्र नुडः आपत्तिः क्रियते. परमश्चासौ दण्डी च इति समासे कृते परम औ दण्डिन् औ इत्यस्ति. परम दण्डिन् इति समस्तपदं तस्मात् पुनः औ प्रत्ययः क्रियते. इदानीं समासे कृते अवयवस्य सुपः लुक् भवति सुपो धातुप्रातिपदिकयोः इत्यनेन. अतः परम औ दण्डिन् औ इत्यत्र उभयोः औ प्रत्ययोः लुकि परमदण्डिन् इति समस्तपदे पुनः समस्तात् सुबुत्पत्तिः इति सिद्धान्तः. तत्र लुप्तयोः सुप्रत्यययोः प्रत्ययलक्षणेन परम इत्यपि पदं दण्डिन् इत्यपि पदम् इति यदि स्वीक्रियते तर्हि दण्डिन् इति प्रत्ययलक्षणेन पदं गमन् ह्रस्वात् परः यहाङ्गम् तदन्तं यत् पदं तस्मात् परस्य अचः इत्यनेन औकारस्य अत्रापि गमुडागमः भवति वा इति प्रश्नः न भवति इति उत्तरम्. यतः प्रत्ययलक्षणेन पदत्वं समासे उत्तरपदत्वे च अपदादिविधौ. उत्तरपदत्वे उत्तरपदस्य पदत्वं न भवति, पदत्वं निषिध्यते. प्रत्ययलक्षणेन पदत्वं न भवति, पदादिविधौ एव भवति. तद्भिन्नस्थले उत्तरपदस्य पदत्वं नास्ति इति सिद्धान्तः. So there are many cases where we have this. Always Uttarapada, the Purvapada is always considered a pada by Pratyaya Lakshana, whereas the Uttarapada is not considered a pada. So because of that, Paramadandena Vityatra Nudagamaha na bhavati. Tatah Atranunasika Purvasya tuva. Atra nama Ruprakarane Roha Purvasya Anunasikaha. Okay. Atra ayam Adhikaraha va Vidhirva iti prashnaha. उभयत्र के दोषाः प्रदर्श्यन्ते. अधिकारपक्षे अत्र ग्रहणं नापेक्ष्यते. अनुनासिकः पूर्वत्रस्य तु वा इत्युक्ते तदग्रे रुप्रकरणे एव अधिकारः, अत्र इति न वक्तव्यम्. यदि विधिपक्षः तर्हि अत्र ग्रहणं सार्थकम्. यतोहि रुप्रकरणे एव अस्य सूत्रस्य प्रवृत्तिः इति दर्शयितुम् अत्र ग्रहणम् अपेक्षितं, किन्तु तु ग्रहणं नापेक्षितम्. पूर्वस्य तु वा इत्यस्ति. तु ग्रहणेन किं ज्ञायते? विशेषः. परस्य नित्यं ऋत्वं पूर्वस्य तु नित्य विकल्पेन अनुनासिकः इति विशेषदर्शनाय तु ग्रहणम्. अधिकारपक्षे अपेक्षितं, यतोहि प्रतिसूत्रम् इतोऽग्रे प्रतिसूत्रं ऋत्वं विधीयते, तेन सह अधिकारेण अनुनासिकः अपि विधीयते. तत्र परस्य नित्यं ऋत्वं नित्यं पूर्वस्य तु विकल्पेन अनुनासिकः इति विशेषप्रदर्शनार्थम् अधिकारपक्षे तु ग्रहणं सार्थकम्. विधिपक्षे तु अनुनासिक एव विधीयते अनेन सूत्रेण. इदं सूत्रमेव विधिसूत्रम्, अनेन सूत्रेण अनुनासिक एव विधीयते. तथा सति तु इति नापेक्षितम्. यत्र द्वयोः विधानं युगपदस्ति ऋत्वस्य तथा अनुनासिकस्य, तत्र
विशेषदर्शनार्थं तु ग्रहणम् अपेक्षितम् एतदेव स्वतन्त्रं विधिसूत्रम् इति चेत् अत्र ऋत्वविधानं नास्ति केवलम् अनुनासिकविधानं तथा सति तु ग्रहणं नापेक्ष्यते अधिकारपक्षे अत्र ग्रहणं नापेक्ष्यते विधिपक्षे तु ग्रहणं नापेक्ष्यते पक्षद्वयेऽपि वा ग्रहणं व्यर्थम् अधिकारः वा भवतु विधिर्वा भवतु वा इति नापेक्षिते किमर्थम् अग्रिमसूत्रमस्ति अनुनासिकात् परोऽनुस्वारः यत्र अनुनासिकः नास्ति तत्र अनुस्वारागमः विधीयते यदि अनुनासिकविधानं नित्यं तर्हि तस्य सूत्रस्य अवकाशः एव नास्ति तेन सूत्रेणैव ज्ञायते अनुनासिकः वैकल्पिकः इति अतः वाग्रहणं सत्पक्षद्वयेऽपि व्यर्थम् इत्येव दीक्षितानां सिद्धान्तः अग्रिमं सूत्रमस्ति अनुनासिकात् परोऽनुस्वारः अनुनासिकात् परः इत्यस्ति वस्तुतः अनुनासिकात् परत्र अनुस्वारागमः नास्ति अनुनासिकं विहाय यत्र अनुनासिकः नास्ति तत्रैव अनुस्वारागमः इत्यत्र ल्यब्लोपे पञ्चमी यथा प्रासादात् प्रेक्ष्यते इत्यत्र प्रासादम् आरुह्य प्रेक्ष्यते इत्यर्थः तथा अत्र अनुनासिकात् परः इत्यत्र अनुनासिकं विहाय परः अनुस्वारः इति अर्थः क्रियते there were a few more points here अनुनासिकात् परः इत्यत्र कस्मात् परः यदि अनुनासिकादिति अवधिं न निर्दिशति it does not indicate the avadhi it just means अनुनासिकां विहाय इत्यर्थः तर्हि कस्मात् परः अनुस्वारागमः इति आकांक्षा विद्यते तत्र उपस्थितत्वात् योग्यत्वाच्च यस्य अनुनासिक योग्यता अस्ति तस्मात् परस्यैव अनुस्वारागमः विधीयते इति संसर्गः विप्रयोगः उभावपि शक्तिग्राहकौ यथा अवत्सा आनीयताम् इत्युक्ते वत्सरहिता गौरेव आनीयते न तु अन्यः प्राणिविशेषः तथा अत्रापि अनुनासिकं विहाय अनुस्वारागमे यत्र अनुनासिकस्य योग्यता अस्ति तस्मात् परस्यैव अनुस्वारागमः इति अर्थात् निश्चीयते So this is what we did last class. So the next sutra is Visarjaniyasya saha. Khari Visarjaniyasya saha syat. Iti sutrarthah. Khari iti etacca mandukapluttya kharvasanayoh iti sutrat anuvartate. Kharvasanayor Visarjaniyah ityatra khari avasane cha pare रेफस्य विसर्गः विधीयते ततः एकदेशे एव खरी इत्येतदेव मण्डूकप्लुत्य यतोहि मध्ये विद्यमानेषु बहुषु सूत्रेषु तस्य अनुवृत्तिः नास्ति तथापि अर्थतः अत्र अनुवृत्तिः स्वीक्रियते ततः अग्रे वस्तुतः एतत् संस्कर्ता इति प्रकरणं संस्कर्ता इत्यत्र कस्य कस्य द्वित्वं भवति इत्यादि तत्र उच्यते कौमुद्याम् अनुस्वार विसर्ग जिह्वामूलीय उपध्वानीय यमानाम् अर्थात् ये अयोगवाहाः माहेश्वरसूत्रेषु न पठिताः तेषाम् अकारोपरि षर्षु च पाठस्य उपसंख्यातत्वेन तेषाम् अच्त्वमपि अङ्गीक्रियते हल्त्वमपि अङ्गीक्रियते अ इ उन् इत्यत्र अकारानन्तरं तेषां पाठः अङ्गीकृतः षर्षु शशसर् इत्यत्रापि तेषां पाठः अङ्गीकृतः अनुस्वार विसर्ग जिह्वामूलीय उपध्मानीय यमानाम् अकारोपरि षर्षु च पाठस्य उपसंख्यातत्वेन अनुस्वारस्यापि अच्त्वात् अचः परस्य यरः इति उच्यते तत्र अनुस्वारस्यापि अच्त्वम् इति अनेन उच्यते ननु अनुस्वारस्य अनच्त्वात् ततः परस्य द्वित्वं न स्यादेव इत्यतः अनुस्वार विसर्गे इत्यादि किमर्थमिदमुच्यते तत्र संस्कर्ता इत्यस्ति सकारः अनुस्वारात् परः सकारः तस्य द्वित्वे कृते त्रिसकारकं रूपं साध्यते संस्कर्ता इत्यत्र अनुस्वारस्य अनच्त्वात् यदि अनुस्वारः अच् नास्ति तर्हि ततः परस्य द्वित्वं न स्यात्
अतः अनुस्वार विसर्गेत्यादि एतेषां सर्वेषाम् अच्त्वमपि अस्ति इति प्रदर्शयितुमेव इदं वाक्यम् अकारोपरि इति तत्रापि अचि अकारानन्तरमेव एतेषां सर्वेषां पाठः ततः इकारः इति यदि तु इकारोपरि पठ्येरन् अच् इत्युक्ते यत्र कुत्रापि भवितुमर्हति अकारात् वा इकारात् वा उकारात् वा किमर्थम् अकारोपरि इत्येव विशिष्य उच्यते इति चेत् यदि तु इकारोपरि पठ्येरन् यदि इकारानन्तरं कुत्रापि अक्षु योगवाहानां पाठः तर्हि पयस्सु यशस्सु इत्यादौ इणः परस्य इति षत्वं स्यात् इन् प्रत्याहारः सर्वदा परनकारेण अतः इ ऊरु अन्ये सर्वेपि अचः इन् प्रत्याहारेण गृह्यन्ते यदि योगवाहानां पाठः इकारानन्तरं स्यात् तर्हि पयः सु इत्यस्ति विसर्गः विसर्गात् परः सकारः एवं यशस्सु विसर्गात् परः सकारः अपदान्तस्य मूर्धन्यः इण्कोः आदेशप्रत्ययोः इण् कवर्गाभ्यां परस्य सकारस्य षत्वं विधीयते तर्हि विसर्गः इण् वर्णः तस्मात् परस्य सकारस्यापि षत्वं स्यात् अत एव अकारोपरि एव पाठः अच् ग्रहणे गृह्यन्ते किन्तु इच् ग्रहणे वा इण् ग्रहणे वा एतेषां ग्रहणं नास्ति इत्यर्थः अच्त्वादिति न च एवं हरिः कर्ता हरिस्मरति इत्यादौ यणादिप्रसङ्गः हरिः कर्ता इत्यस्ति हरि इत्यत्र इकारः इकारात् परः विसर्गः विसर्गस्य अच्त्वात् इको एणचि इत्यनेन स्यात् हरिं स्मरति अत्रापि इकारात् परः अनुस्वारः अनुस्वारे परे इकारस्य यणादेशः स्यात् इति प्रश्नः न च एवं हरिः कर्ता हरिं स्मरति इत्यादौ यणादिप्रसङ्गः किमर्थं त्रिपादीस्थत्वेन विसर्गादीनाम् असिद्धत्वात् हरिः इत्यत्र हरिस् इत्यस्ति तत्र ससदशोरुः खर्वसानयोर्विसर्जनीयः इति विसर्गः उभयमपि त्रिपाद्याम् अस्ति अतः असिद्धम् बोत् ऋत्वा एंड विसर्ग आर् असिद्ध टु इकार हरिं स्मरति इत्यत्र मोनुस्वारः इत्यनेन अनुस्वारः सोऽपि त्रिपादीस्थः अनुस्वारस्यापि असिद्धत्वम्. So in all such cases, because of asiddhatva, we don't have the swarasandhi happening even when followed by anuswara or visarga. But for dvitva and other things, anuswara and visarga are treated as ach, both as ach and hal as required. Okay, because in samskarta itself, anuswaravatam anuswarasyapi dvitve, anuswarasyapi dvitvam kriyate. Katham पुनः तस्य शर्त्वात् शर्षु च पाठात् यर्त्वमस्ति अचः परस्य यरः द्वे वा स्तः न तु अचि इत्युच्यते स मु स इत्युक्ते अकारात् परस्य यरः नाम अनुस्वारस्य द्वित्वं स्यात् न तु अचि. अतः अनुस्वारस्य अच्त्वम् आश्रित्य सकारस्य द्वित्वं क्रियते, हल्त्वम् अर्थात् यर्त्वम् आश्रित्य तस्यापि द्वित्वं क्रियते, अनुस्वारस्यापि द्वित्वम्. अनुस्वारवताम् अनुस्वारस्यापि द्वित्वे 12 अनुस्वारस्यापि द्वित्वे इति अपिशब्दात् ककारस्य संस्कर्ता इत्यत्र सकारस्य अस्ति, अनुस्वारस्य द्वित्वं ककारस्यापि द्वित्वं. संस्क इत्यत्र ककारस्यापि द्वित्वं क्रियते. शरःखयः इति सूत्रेण तेन द्वित्वं. शरः परस्य खै वर्णस्य इत्यनेन ककारस्यापि द्वित्वं क्रियते. येषाम् अष्टादशानां तकारस्य द्वित्वे वचनान्तरेण पुनर्द्वित्वे च एकतं द्वितं त्रितम् इति 54. संस्कर्ता इत्यस्ति, तत्र तकारस्य द्वित्वं कर्तुम् इष्यते. अचोरहाभ्यां द्वे इत्यनेन आदौ द्वित्वं क्रियते. अचः पराभ्यां रेफहकाराभ्यां परस्य यरः द्वित्वं. रेफात् परस्य तकारस्य संस्कर्ता इत्यत्र रेफात् परस्य तकारस्य अचोरहाभ्यां द्वे इत्यनेन द्वित्वं क्रियते. येषाम् अष्टादशानां तकारस्य द्वित्वे वचनान्तरेण पुनर्द्वित्वे ततः यणोमयो द्वे वाच्ये इत्यपि सूत्रमस्ति. यणः परस्य मै वर्णस्य द्वित्वं भवति इति.
रेफः यण् तस्मात् परस्य मयः नाम तकारस्य पुनः द्वित्वं कर्तुं शक्यते। एकं लक्षणं सकृत् प्रवृत्तिः लक्ष्ये लक्षणं सकृदेव प्रवर्तते इति नियमः। किन्तु अत्र एकवारं द्वित्वम् अचोरहाभ्यां द्वे इत्यनेन द्वितीयवारं तु यणोमयो द्वे वाच्येन, अतः लक्षणान्तरेण तदेव कार्यं पुनः विधातुं शक्यम्। एकं सूत्रम् एकस्मिन् लक्ष्ये सकृदेव प्रवर्तते इति सिद्धान्तः। एकस्यैव सूत्रस्य पुनः पुनः प्रवृत्तिः कर्तुं न शक्यते, किन्तु भिन्नेन सूत्रेण तदेव कार्यं चेत् कर्तुं शक्यते। अत एव तकारस्य प्रथमतया अचोरहाभ्यां द्वे इत्यनेन द्वित्वं पुनः यणोमयो द्वे वाच्ये इत्यनेन अपि द्वित्वं, तेन एकतं द्वितं त्रितम् इति त्रीणि रूपाणि सिद्ध्यन्ति। वचनान्तरेणेति अचोरहाभ्याम् इति कृतेऽपि यणोमयः इति भवत्येव इति भावः। Any questions? अग्रिमं सूत्रमस्ति पुमः खय्यं परे। पुमः इत्यस्ति, वस्तुतः पुंस् इति शब्दः, पुमान् पुमांसौ पुमांसः इत्यत्र पुंस् इति शब्दः। पुंसः संयोगान्तलोपे कृते अवशिष्टभागस्य इदम् अनुकरणम्। पुंस् स् इति वा भ्याम् इत्यादिषु वा संयोगान्तं यत् पदं पदन्तस्य लोपः स्यात् इत्यनेन सकारस्य लोपे कृते पुम् इति भवति, तस्य अनुकरणम् इदम्। पुमः इत्यत्र वस्तुतः पुंसः इति भवेत्, किन्तु संयोगान्तलोपे कृते अवशिष्टभागस्य अनुकरणं कृत्वा पुम् पुमः इति उच्यते। अम्परे खयि पुं शब्दस्य रुः स्यात्। खयि खयि वर्णे परे ऋत्वं विधीयते। इति कौमुदी। व्युत्पत्तिपक्षे अप्रत्ययस्य इति षत्वपर्युदासात् कहपयोः प्राप्तौ, अव्युत्पत्तिपक्षे तु षत्वप्राप्तौ सम्पुङ्कानाम् इति सः। पुंस्कोकिलः इति रूपम् उच्यते। पुंस् कोकिलः इत्यस्ति। इदुदुपधस्य च अप्रत्ययस्य इति सूत्रमस्ति। तत्र किं भवति यदि एतद् नास्ति तर्हि वस्तुतः किं भवेत् इति प्रश्ने इदुदुपधस्य च अप्रत्ययस्य इत्यस्ति। प्रत्ययभिन्नस्य सकारस्य विषये उच्यते। इदुदुपधस्य इकारे उकारे इकारः उकारो वा उपधायाम् अस्ति चेत् तत्र पुंस् शब्दः उणादिप्रत्ययान्तः डुम्सुन् इति प्रत्ययः क्रियते। डुम्सुन् प्रत्यये कृते तत्र प्रत्ययस्य प उंस् इत्यस्ति। पाति इति पुमान् अथवा पुनाति इति पुमान् द्वाभ्यां धातुभ्यां निष्पाद्यते। तत्र धातोः डुम्सुन् इत्यत्र डित्वात् धातोः टेः लोपः, पा इति वा पु पु इति वा धातोः टेः लोपः प उंसुन् इत्यस्ति, तथा पुंस् इति भवति। तत्र उणादयः उणादीनि अव्युत्पन्नानि प्रातिपदिकानि इति एकः पक्षः, व्युत्पन्नानि प्रातिपदिकानि इति अपरः पक्षः। सो अव्युत्पन्नानि प्रातिपदिकानि इति पक्षे किं भवति, व्युत्पत्तिपक्षे किं भवति। व्युत्पत्तिपक्षे नाम उणादीनि व्युत्पन्नानि, तत्र प्रकृतिप्रत्ययविभागः दृश्यते इति पक्षे पुंस् इत्यत्र यः सकारः सः प्रत्ययस्य सकारः, डुम्सुन् इति उणादिप्रत्ययस्य सकारः। अतः अप्रत्ययस्यैव षत्वं विधीयते इत्यतः प्रत्ययस्य यः सकारः तस्मात् परस्य कहपयोः प्राप्तौ जिह्वामूलीयः एव प्राप्नोति। ऋत्वे कृते ऋत्वस्य विसर्गे तस्मात् परस्य क्षम्यतां पुंस् इत्यत्रैव तस्यैव विसर्गे कृते कहपयोः प्राप्तौ जिह्वामूलीयस्य उपध्मानीयस्य वा प्राप्तिः अस्ति। अव्युत्पत्तिपक्षे तु षत्वप्राप्तौ
यदि उणादीनि अव्युत्पन्नानि प्रातिपदिकानि इति उच्यते तर्हि अप्रत्ययस्य इति न सम्बध्यते अयं प्रत्ययस्य सकारः इति न पुंस् इत्येव अव्युत्पन्नं प्रातिपदिकम् so pums is only considered as a pratipadika where the prakriti and pratyaya are not recognized separately तथा सति इदुपधस्य च अप्रत्ययस्य इत्यनेन शत्वं प्राप्नोति उभयं निवार्य सम्पुङ्कानां सो वक्तव्यः इत्यस्ति संस्कर्ता इत्यत्रापि तथैव अत्रापि पुंस्कोकिलः इत्यत्रापि सकारः विधीयते उभयं निवार्य सकारः पर्युदासादिति इदुपधस्य इति शत्वविधायके सूत्रे इति भावः अप्रत्ययस्य इति शत्वपर्युदासाद् इत्युच्यते शत्वस्य निषेधः शत्वं न भवति अप्रत्ययस्यैव शत्वम् इति कुत्र इति चेत् इदुपधस्य च अप्रत्ययस्य इति सूत्रे अप्रत्ययस्य यो विसर्गः इति वैयधिकरण्येन व्याचक्षाणानां प्राचां मते न इदम् तत्र पुनः इदुपधस्य च अप्रत्ययस्य इत्यत्र अप्रत्ययस्य इत्यत्र द्वेधा क्रियते अप्रत्ययस्य सस्य इत्यस्ति यत्र प्रत्ययः एव सकारः तस्य इति वा अथवा प्रत्ययस्य अवयवः यः सकारः तस्य वा इति प्रश्नः when you say apratyayasya sasya what is the relation is it abheda that is the sakara itself has to be the pratyaya that is the whole pratyaya has to be sakara or it can be a part of a pratyaya say if you have say sip where ikara is gone then s itself is the pratyaya or say supratyaya so sakarah eva pratyayah kintu jas ityatra va dumsun ityatra va sakarah pratyayasya avayavah na tu purnah pratyayah so tatra katham iti prashnah vayyadhikaranyena अन्वयः वा सामानाधिकरण्येन अन्वयः वा अप्रत्ययस्य यः विसर्गः इति यदि उच्यते अर्थात् वैयधिकरण्येन अन्वयः इति यदि अङ्गीक्रियते तदैव अत्र अप्रत्ययस्य इति शत्वप्राप्तिः excuse me just for a moment I'll be back
Hello. Yeah, I'm sorry. My daughter got up, so I had to. Oh. Apratyayasya यः विसर्गः. Two ways of interpreting it. प्रत्ययावयवः न भवति यः सकारः तस्य यदि वैयधिकरण्येन अन्वयः. So अप्रत्ययस्य नाम प्रत्ययावयवः न भवति यः सकारः. That sakara which is not a part of a pratyaya इति अन्वयः. यदि समानाधिकरण्येन अन्वयः क्रियते प्रत्ययः एव सकारः सः न भवति इति अप्रत्ययस्य. The pratyaya itself is a sakara or sakara is part of a pratyaya. So Pracham mate, according to the older school of thought, apratyayasya यः विसर्गः इति वैयधिकरण्येन अन्वयः. नाम यत्र सकारः प्रत्ययस्य अवयवः न भवति तत्र इति. तथा सति षत्वपर्युदासात् अयमपि प्रत्ययस्य अवयवः सकारः पुंस् इति. अतः षत्वं न भवति जिह्वामूलीय उपध्मानीयस्य प्राप्तिः इति भवति. अप्रत्ययस्य यो विसर्गः इति वैयधिकरण्येन व्याचक्षाणानां प्राचां मतेन इदम्. वक्ष्यमाणरीत्या सामानाधिकरण्येन अन्वयेतु षत्वप्राप्तौ इति बोध्यम्. So वक्ष्यमाणरीत्या अत्रैव अग्रे यत्र कौमुद्याम् इदं सूत्रं व्याख्यास्यते इदुदुपधस्य च प्रत्ययस्य इति तत्र समानाधिकरण्येन अन्वयः इति प्रदर्श्यते. अर्थात् प्रत्ययः सकारः भवेत्. So pratyaya should entirely be sakara with no other letters. यथा सुप्रत्ययः अनुबन्धे लुप्ते स सकार एव प्रत्ययः न तो अन्यः कश्चिदस्ति कश्चिद् वर्णः तत्र अस्ति. अतः वक्ष्यमाणरीत्या समानाधिकरण्येन अन्वयेतु. सो समानाधिकरण्येन अन्वये कृते व्युत्पत्तिपक्षे अपि इवन इन व्युत्पत्तिपक्ष प्रत्ययः पूर्णतया सकारः न उंस् इति प्रत्ययः अस्ति न तु केवल सकारः. अतः व्युत्पत्तिपक्षे अपि षत्वप्राप्तिः अस्ति. वक्ष्यमाणरीत्या समानाधिकरण्येन अन्वयेतु शब्दप्राप्ताव् इति बोध्यम्. व्युत्पत्तिपक्षे अपि अव्युत्पत्तिपक्षे अपि षत्वस्य प्राप्तिः अस्त्येव. षत्वप्राप्तौ सम्पुङ्गानाम् इत्यनेन सत्वं विधीयते. पुंस्कोकिलः तत्र सत्वे रुः पुं शब्दस्य संयोगान्तलोपे कृते पुम् इत्यस्ति तत्र ऋत्वं क्रियते. रोः विसर्गः ततः सत्वं. रोः पूर्वस्य अनुनासिकः अत्र अनुनासिकः पूर्वस्य तु वा इत्यनेन अनुनासिके पुंस्कोकिलः इति. अनुनासिकात् परोनुस्वारः इत्यनेन अनुस्वारागमे कृते पुंस्कोकिलः इति रूपद्वयम्. ख्यान्यादेशे न पुङ्ख्यानम् इत्युच्यते. चक्षिणः ख्याय् इति सूत्रमस्ति. चक्षिङ् इति धातुः चक्षिङ् व्यक्तायां वाचि आचक्षते नाम वदति इत्यर्थः. आचष्टे आचक्षाते आचक्षते इति रूपम्. तत्र चक्षिणः ख्याय् इति आदेशः विधीयते आर्धधातुकेषु. So whenever it is followed by an ardhadhatuka pratyaya, chaksh is replaced by khya. ख्यान्यादेशे न ख्यायादेशे परतः पुमः खय्यं परे इत्यनेन ऋत्वं न भवति. अतएव पुं ख्यानम् इति स्थिते पुंख्यानम् इत्येव रूपम् इति उच्यते. ख्यायादेशे इति आदेशो हि उपदेशे ख्यादिः. असिद्धप्रकरणे णत्वानन्तरं ख्यायः शस्य यत्वं विकल्प्यते. So this ख्यायादेश is a separate very extensive point of argument in the Mahabhashya. Chakshingaha khyai, the sutra says khyai, okay, but there are many cases where a khyai would pose problems. So what the Bhashyakara does, adesho hi upadeshe kshadihi. So he says the adesha actually originally in the upadesha is kshadi, that is khakara nantaram shakaraha, तालव्य शकारः श्रूयते. असिद्ध प्रकरणे नत्वानन्तरं क्षायः शस्य यत्वं विकल्प्यते. तद् भाष्य सेस् क्षायः शस्य यो वा इति भाष्ये अस्ति. तत्र शकारस्य स्थाने यकारादेशः विधीयते. विहिते ख्याय् इति भवति. अतः
प्रयोगे यकारः श्रूयते इन् प्रयोग विहीयते यकार किन्तु प्रक्रियादृष्ट्या असिद्धप्रकरणे अस्ति इदम् अतः बहूनां सूत्राणां दृष्ट्या इदं यत्वम् असिद्धम् so many sutras treat the adesha as kshai and not khyai okay so the prayojanas are told just now tena suprakhyena nivrittam sauprakhyam tatra bhavah sauprakhyiyah so suprakhya ityasti tatra prakhya iti khyayadeshah तत्र तद्धित प्रत्ययः अस्ति यत्वस्य असिद्धत्वात् धन्वयोपदात् इति उयि न इति प्रयोजनानि इत्यादि प्रयोजनानि आकरे स्थितानि so he shows what is the use of interpreting it this way because anyway in the prayoga we are hearing yakara okay prayoge sarvatra yakara eva shruyate tarhi kim prayojanam shakara sahitasya upadeshasya iti chet sauprakhyiyah iti drishyate सुप्रख्य इति कश्चन तेन निर्वृत्तं कृतं सौप्रख्यम् अस्ति सौप्रख्ये भवः सौप्रख्यीयः इति तत्र सौप्रख्य शब्दात् तत्र भवः इत्यर्थे कः प्रत्ययः स्यात् इति प्रश्नः so this is in the tadhitas which pratyaya do we add dhanvayopadhat ui iti सूत्रमस्ति धन्व योपधात् यदि यकारः उपधायाम् अस्ति तर्हि वी इति प्रत्ययः okay I think the sutra number should be wrong here because this is not in the dhanvayopadhat is in the tadhita prakarana as far as I know so it should be probably 5-2 something okay not 8-2 anyway dhanvayopadhat यदि यकारः उपधायाम् अस्ति तर्हि वी इति प्रत्ययः विधीयते इदानीं यत्वस्य असिद्धत्वात् क्षायादेशः इति यदि स्वीक्रियते तर्हि तत्र यकारः यत्वम् असिद्धम् असिद्धत्वात् शकारः अस्ति उपधायां तथा सति उयि न भवति so we do not have we here we can be prevented by assuming the adesha is kshadi and yatva is asiddha अतः वृद्धाच्छः इत्यनेन छप्रत्ययः छप्रत्ययस्य ई आदेशे सौप्रख्यीयः इति रूपम् so this is one of the prayojanas of making it kshadi in upadesha so there are many more which we'll see right now एवं च यस्त्वस्य असिद्धतया अम्परत्वा भावात् अत्रापि पुमः खयि अम्परे इत्यस्ति ख्याय् इति यदि यकारः तर्हि सः अपि अम् तस्मिन् परे पुमः खयि इत्यने पुमःखय्यं परे इत्यनेन ऋत्वस्य प्राप्तिः यदि आदेशः क्षादिः इति स्वीक्रियते तर्हि खकारात् परत्वेन शकारः अस्ति शकारः अम् वर्णः न तथा सति पुमःखय्यं परे इत्यस्य प्राप्तिरेव नास्ति so the vartika here khyayadeshena is not an independent vartika that is it is not required as an independent vartika so he says khyayadeshe na bhavati so किमर्थं न भवति तत्र यकारः नास्ति शकारः एव अस्ति यकारस्य असिद्धत्वात् शकार एव अस्ति तस्मात् अम्परत्वाभावात् पुमःखय्यं परे इत्यनेन ऋत्वं न भवति इत्यर्थः so yeah dhanvayopadhanui is apparently 4-121 so there is some mistake in the file so I'll correct it so ऋत्वं न इति चेत् पुंख्यानम् इत्येव रूपम् पुंख्यानम् इति चक्षिणः ल्युट् ख्यान्यादेशः so you have the चक्ष धातुः तस्य ल्युट् प्रत्ययः ल्युट् प्रत्यये यु इति शिष्यते युवोरनाकौ इत्यनेन अन इति भवति तथा च ख्यायादेशे ख्या अन ख्यान पुंख्यान पुंख्यान इति रूपम् ननु आदेशः इह दुर्लभः वर्जने प्रतिषेधः अस् अनयोश्च इति वार्तिकात् इति चेत् अत्र ख्यायादेशः भवति वा इति प्रश्नः यतोहि वार्तिकद्वयमस्ति ख्यायादेशविषये वर्जने प्रतिषेधः अस् अनयोश्च सो वर्जनार्थे ख्यायादेशः न भवति अस् प्रत्यये तथा अन् प्रत्यये च न भवति इति वार्तिकमस्ति तथा सति अत्र अन पुंख्यानम् इत्यत्र ल्युट् इति अन प्रत्ययः तस्मिन् परे कथं ख्यायादेशः इति प्रश्नः तत्रोच्यते सत्यं बहुलं तणि
अन्नवधकगात्रविचक्षण अजिराद्यर्थम् इति वार्तिके बहुलग्रहणात् समाधेयम्. So he says that is true. वार्तिकमस्ति असनयोश्च प्रतिषेधः उच्यते. तथापि अन्यद्वार्तिकमस्ति बहुलं तणि अन्नवधकगात्रविचक्षण अजिराद्यर्थम् इति. So तणि इत्यत्र संज्ञाच्छन्दसोः इत्यर्थः क्रियते. So I don't know how actually tani is supposed to mean samyachandasohu. I wanted to refer to the Mahabhashya, but I could not. So anyway, the artha given by Kayyata is samyachandasohu sarve adeshaha dhatvadeshaha. There are many dhatvadeshas which are given in the second chapter. Okay? For example, ado jagdhihi ad ityasya lyaptikiti lyapratyaye kiti ti cha तकारादौ प्रत्यये च जग्धि इति आदेशः क्रियते. हनो वधः हन इत्यस्य वधादेशः क्रियते. इन् इति धातोः गा इति आदेशः. चक्षिणः ख्याय अजेः वि. So all these are धात्वादेशास् which are given in one subprakarana of the अष्टाध्यायी. तत्र सर्वत्र एते आदेशाः विकल्प्यन्ते संज्ञाच्छन्दसोः इति कैयटः अत्र अस्य वार्तिकस्य व्याख्याने वदति. किमर्थम् अन्न इत्यस्ति अद् धातोः प्रत्ययः सः तत्र जग्ध्यादेशः न कृतः. वधक इत्यस्ति हनः वधादेशः कृतः even when the nimitta is not there. So निमित्ताभावेपि वधादेशः श्रूयते. गात्रम् इत्यत्रापि इणः गा इति आदेशः दृश्यते निमित्ताभावेपि. even though the sutra specifies specific nimittas इणो गा लुङि इत्युच्यते तदभावेपि गा आदेशः श्रूयते. विचक्षणः इत्यत्र चक्ष धातोः ख्यायादेशः न दृश्यते. So it is all, it's like there are some cases where the adesha should have been there, it's not found, and in some cases where there is no nimitta for the adesha but yet the adesha is done. Okay? So for all this he says bahulam bahulagrahanam kartavyam क्वचित् प्रवृत्तिः क्वचित् अप्रवृत्तिः इति बहुलग्रहणस्य प्रयोजनम्. अतः संज्ञाच्छन्दसोः सर्वे आदेशाः बहुलं भवन्ति इति वार्तिकम्. तेन अत्रापि ख्या आदेशः यद्यपि असनयोश्च इत्यनेन निषिध्यते तथापि बहुलग्रहणात् ख्यायादेशः कृतः पुंख्यानम् इति. Because in other cases where say vichakshana where you have the same lyut, okay, same lyut adesha is not seen. Vi upasarga purvakasya chaksh dhatoh lyut pratyaya pare adeshah nasti. Vichakshanah iti rupam chaksh ityeva shruyate. Kintu ख्यानम् इत्यपि अस्ति. कथम् इति प्रश्नः. तत्र बहुलग्रहणात् समाधेयम्. बहुलं तणि अन्नवधकगात्रविचक्षणाजिराद्यर्थम् इति वार्तिके बहुलग्रहणात् समाधेयम्. Clear? Any questions? तथा च क्षादित्व प्रयोजन गणनमार्तिकम्. So he says तत्र किमुच्यते ख्या इत्यत्र उपदेशे क्षादिः इत्युक्त्वा तस्य प्रयोजनानि कानि क्षादित्वस्य प्रयोजनानि कानि इति एकस्मिन् वार्तिके उक्तानि. रुविधिः पुंख्यानं णत्वं पर्याख्यानं निष्ठानत्वम् आख्यातम् इति त्रीणि प्रयोजनानि उच्यन्ते. किं रुविधिः पुंख्यानम् इत्यत्र क्षादित्वात् ऋत्वं न भवति. अत्र यकारस्य असिद्धत्वात् अम्परकत्वाभावात् ऋत्वं न भवति इति एकं प्रयोजनं क्षादित्वस्य. णत्वं पर्याख्यानं परि आख्यानम् इत्यस्ति. अत्र रेफः अस्ति. रेफात् परस्य नकारस्य अट्कुप् वाङ्नुं व्यवाये णत्वं. सो परि आख्यानं यदि यकारः अस्ति यकारः अट् ककारः कु अन्ये सर्वेपि वर्णाः तेषु अन्तर्भवन्ति इत्यतः णत्वं प्राप्नोति. किन्तु यदि क्षादित्वम् अङ्गीक्रियते तर्हि शकारः अस्ति. शकारः अट् कु पु आङ् इत्येतेषु न अन्तर्भवति. अतः णत्वं वार्यते. सो णत्वम् आरणमपि प्रयोजनं पर्याख्यानम् इत्यत्र क्षादित्वस्य प्रयोजनम्. एवमेव निष्ठानत्वम् आख्यातम्. तत्रापि संयोगादेरातो धातो यण्वतः इत्यनेन यण्वतः धातोः
Sanyogadehe yanvatah. If it begins with a sanyoga and has a yan letter, then the takara is converted to a nakara. Kintu atra शकारः यदि अस्ति क्षादित्वम् अङ्गीक्रियते तर्हि शकारः यद्यस्ति तर्हि नत्वस्य प्राप्तिः नास्ति. सो एतान्येव क्षादित्वप्रयोजनानि. शकारेण व्यवधानात् कृत्यचः इति णत्वं न पर्याख्यानम् इत्यत्र तथा आख्यातम् इत्यत्र संयोगादेरातो धातो यण्वतः इति नत्वं न यत्वस्य असिद्ध्या यण्वत्ता विरहात्. यणेव नास्ति अतः अस्मात् सूत्रात् नत्वं न भवति. एवं च नध्याख्या इति सूत्रे ख्याग्रहणं न कर्तव्यम् इति भावः. Now this आख्यातं निष्ठानत्वं, I mean not having निष्ठानत्व is given as a prayojana for kshaaditva. किन्तु तत्र एकं सूत्रमेव अस्ति. न ध्याख्या पृ मूर्च्छिमदाम् इति सूत्रमस्ति. निष्ठानत्वस्य निषेधार्थं सूत्रम्. तत्र ख्याग्रहणम् अस्ति. यद्यपि क्षादित्वं नास्ति तथापि अत्र ख्याग्रहणमस्ति इत्यतः निष्ठानत्वं निषिध्यते. इदानीं यदि क्षादित्वेनैव एतत् प्रयोजनं सिद्ध्यति. So it being kshadi has many prayojanas, right? So as in preventing ruvidhi in punkhyanam, preventing natva in paryakhyanam. So there are many such prayojanas. Preventing vi in sauprakhya. So there are many prayojanas for kshadi. So by the same being it kshadi, nishthanatva can also be prevented. Tatha sati nadhyakhya iti sutre khyagrahanam na kartavyam. Now it is not required to include khya in this sutra. Okay, so we can take that out and just have a sutra as na dhya pru murchimadam laghavam siddhyati kshaditvadeva nishthanatvam nishidhyate iti. Evancha nadhyakhya iti sutre khyagrahanam na kartavyam iti bhavaha. नच ख्या प्रकथने इत्येतदर्थं तत् इति वाच्यं तस्य सार्वधातुकमात्रविषयत्वात्. Now this khya, there are two khyas which we hear in dhatus. Ekam tu chakshingaha khya iti adeshah kriyate ardhadhatuke. Khya prakathane ityeva dhaturapi asti. There is also an independent dhatu called khya in the same meaning. Prakathane vachane ityeva arthe asti. So there is a vibhaga there. The original dhatu is used only in sarvadhatukas. Okay, whereas the in ardhadhatukas it is always chaksha dhatu which has the khyai adesha. So that has been clearly told in the bhashya. Nacha khya prakathane ityetadartham tat iti vachyam. Nadhyakhya iti sutre khya grahanam natu khyai adeshartham kintu khya iti dhatvartham. So this could be to prevent the natva for the dhatu. In case of the adesha is treated as kshadi, therefore natva can be prevented. But what about the original khya dhatu? Tadartham atra khya grahanam iti vaktum na shakyate. Kimartham tasya sarvadhatuka matra vishayatvat. That dhatu khya prakathane is used only in sarvadhatukas. Ardhadhatuka pratyaye tasya prayogaha nasti anabhidhanat ityeva siddhantah. Okay, so we do find it in some cases. There are some dhatus which are used only in sarvadhatukas. For example, if you find asadhatu, use of asadhatu is found only in sarvadhatukas. Nadadhatukeshatu aster bhuhu ityanena bhu adeshah kriyate. So asadhatu actually does not have any forms in ardhadhatuka. We will see what is sarvadhatuka and ardhadhatuka in the tinganta prakriya. Okay, ting shit sarvadhatukam. A shit pratyaya or a ting pratyaya is called sarvadhatuka, and there are 4 sarvadhatuka lakaras: lat, lot, lang and vithiling. All the rest are called ardhadhatuka lakaras. So asadhatu has forms only in 4 lakaras: asti, astu, asit and syat. If you wrote to lit, it is babhuva, lut bhavita, lit lrit bhavishyati. You don't have forms of asadhatu because asadhatu is a sarvadhatuka dhatu. It is used only in sarvadhatukas. In ardhadhatukas it is replaced by bhu, meaning it does not have forms. So the forms we use of
bhu, which is of the same meaning. So we use forms of bhu. Similarly, this kya prakathane dhatu does not have forms in ardhadhatuka lakaras. It has forms only in sarvadhatukas. Therefore, there is no possibility of having the nishtha, that is kta pratyaya, on the kya dhatu, because tak pratyaya is an ardhadhatuka. So the kya dhatu will not have nishtha pratyaya at all. So there is no possibility of it, there is no need to prevent nishthanatva for the kya dhatu. For the adesha, that is chakshingaha kshaya deshe, kshaditvat nishthanatvam nivaryate. Ataha nadhyakhya iti sutre kya grahanam napekshite. न च ख्या प्रकथने इत्येतदर्थं तत् इति वाच्यं तस्य सार्वधातुक मात्र विषयत्वात् अतएव सस्थानत्वं नमः ख्यात्रे इति उत्तरपार्तिकं प्रमाणम्. कथं ज्ञायते ख्या धातोः अर्धधातुके प्रयोगः नास्ति इति? तत्र सस्थानत्वं नमः ख्यात्रे इति उत्तरवार्तिकं. नाम ख्यादित्वस्य किं प्रयोजनम् इति पृच्छन् वार्तिककारः नमः ख्यात्रे इत्यपि उदाहरणं ददाति. So in the first vartika he gave three prayojanas like ruvidhihi punkhyanam, natva nivaranam paryakhyanam, tatha nishthanatvam akhyatam. So these three are prayojanas for making it kshadi. So next he also gives jihvamuliya nishedha as a prayojana. Namah khyatre asti sasthanam iti jihvamuliyasya pracham samya. So what we know as jihvamuliya, it is visarga followed by kakara or khakara, was referred to as sasthana by ancient Vaiyakaranas. Now, in namaha khyatre, right, you have namaha, visarga followed by khakara. So actually there should be jihvamuliya. Okay. Kintu sharpare visarjaniyaha iti sutramasti. That is what we do in say ksha whenever followed by ksha. वासः क्षौमम्. यदि क्षकारः अस्ति ककारात् परत्र मूर्धन्य शकारः, सो शर्परे खरि विसर्जनीयस्य विसर्ग एव स्यात्. There is no jihvamuliya here, the visarga itself. Kshamah kshamah samiranah. So we don't say kshamah kshamah because there is no jihvamuliya. If after the khar, after the kakara or khakara there is shar varna, sharpare, shashasa, then visarga will be replaced by visarga itself. There is no jihvamuliya or any other karya. Now in namaha khyatre, he says there is no jihvamuliya. Visarga is replaced by visarga. Why? Kshadi. The adesha, as we saw, is kshadi. There is khakara followed by shakara. Shakara is shar. अतः शर्परे विसर्जनीयः इत्यनेन विसर्जनीय एव भवति. नमः ख्यात्रे इति न भवति. नमः ख्यात्रे इत्येव रूपम् इति अग्रे वार्तिकेन उच्यते. सस्थानत्वं नमः ख्यात्रे. जिह्वामूलीय निषेधः, जिह्वामूलीय अभावः अपि प्रयोजनं ख्यादित्वस्य. यथा नमः ख्यात्रे इत्यत्र जिह्वामूलीयः न भवति इति अग्रिमवार्तिके उच्यते. यदि स्वतंत्रोपि धातुः अर्धधातुके इष्येत, if the kya prakathane dhatu, the independent dhatu, were to be used in ardhadhatukas, tada jihvamuliyasya durvarataya. Then even if we prevent jihvamuliya in case of adesha, चक्षिणः ख्यायादेशे जिह्वामूलीये निवारिते अपि स्वतन्त्रस्य धातोः ख्याता इति प्रयोगः तत्र जिह्वामूलीयः स्यादेव. There is no way to prevent jihvamuliya in namah khyatre, namah khyatre. Okay. Yadi swatantrophi dhatuhu ardhadhatuke ishyeta. If independent dhatu were also to be used in ardhadhatukas, then jihvamuliyasya durvarataya. You cannot prevent jihvamuliya for the dhatu by any way. Ataha idam vartikam asangatam syat. So this vartika will not make sense. So by the vartika itself we know that the independent dhatu kya prakathane is used only in sarvadhatukas. In ardhadhatuka we have the chaksha dhatu being replaced by kya. Yattu haradatta madhavadibhihi uktam kya dhaturapi kshadihi yatva vidhihi api ubhayasadharanaha iti tachintyam. Now some of these haradatta madhava etc. they think that the dhatu also is kshadi.
It is not just chakshingah khyai, the khyai adesha which is kshadi, the dhatu itself is kshadi, yatva vidhihi api ubhaya sadharanaha. Kshayo shasya yova iti yatvam yad vidhiyate, tadapi ubhaya sadharanaha. So both the dhatu and the adesha begin with ksha, and in both cases shakara is replaced by yakara. That is what they say. Okay. Tata chintyam. So that does not seem to be right. Why? Bhashye chakshingaha eva upakramat. In the bhashya where he discusses the kshaya desha, he mentions only chakshing. He does not mention the kya dhatu. Bhashye chakshinga eva upakramat. Sarvadhatukepi khyadi prayoga pattescha. Okay, that is one thing. And the second thing, in the sarvadhatukas also, if you say that the dhatu is also kshadi and yakara is given optionally, then even in sarvadhatukas you would have to hear the kshadi. Okay, the adesha for the yakara adesha for shakara is optional. So you would have to hear the shakara even in sarvadhatukas, which is not required. Nacha ishtapattihi, it is not heard. Sarvadhatukeshu shakara prayogaha kutrapi na shruyate. Ardhadhatukeshveva yakara prayogopi shruyate, shakara prayogopi shruyate. Madhavena ardhadhatukeshu eva ayam kshadihi iti uktatvat. Ardhadhatukeshveva shakarasya shravanam iti madhavena swayam uktamasti. Sarvadhatuke anabhidhanasya eva sharani kartavya patya. So, since shakara is not found anywhere in sarvadhatukas, you would have to say anabhidhanam. Yadi swatantraha api kya dhatuhu kshadihi tasya yakaradeshaha iti uchyate, tarhi sarvadhatukeshu kimartham shakaraha na shruyate iti prashnaha udeti. Tatha sati anabhidhanan na shruyate. Anabhidhana is where there is no prayoga. Okay? Abhidhanam nasti ityeva vaktavyam. Anabhidhanasyaiva sharani kartavyatva patya gauravagrastatvacha. And it is also, lot of gaurava in saying that the kya dhatu is also kshadi. It has yakara desha. There is no prayojana for it being shakaradi. And also to prevent to explain the shakara not being heard in sarvadhatukas, you would have to resort to anabhidhana. So all these cases are gaurava, lead to gaurava. So the final siddhanta is kya prakathane iti dhatuhu kyadireva tatra yakara eva asti tasya dhatuhu sarvadhatukeshveva prayogaha. Chakshingaha yaha kya iti adeshaha vidhiyate saha kshadihi tasya ardhadhatukeshveva prayogaha. Shakarasya asiddhakande yatvam vidhiyate tasya yatvasya asiddhatvat kanichana karyani nivaryante. यथा ऋत्वम निवार्यते, णत्वम निवार्यते, निष्ठानत्वम निवार्यते, जिह्वामूलीयः निवार्यते. So to prevent all these karyas, the khyai adesha is made kshadi. Okay. Any questions? Clear with it so far? Syadetat. So let that be there. So we have punkhyanam, tatra rutvam na bhavati. Kuto na bhavati? Khyanam iti chakshingaha khyaya deshaha sacha kshadihi. Tatra talavya shakaraha asti. Shakarasya yatva deshaha tasya asiddhatvat. Shakaraha asti. Shakaraha na अतः पुमः खयि अंपरे अंपरे खयि एव ऋत्वं भवति. अत्र अंपरकत्वं नास्ति इत्यतः ऋत्वं नास्ति इत्युच्यते. अतः पुंख्यानम् इत्यत्र इति रूपम्. इदानीं बहवः पुमांसः अस्मिन् कुले बहुपुं ख्याति इत्यत्र ऋत्वं स्यात्. नौ he says बहवः पुमांसः अस्मिन् कुले इत्यर्थे बहुपुं इति रूपं भवति. Okay, when you do a बहुव्रीहि समास बहुपुंस् इत्यस्ति तत्र संयोगान्तस्य लोपः इति सकारस्य लोपे बहुपुं इति अस्ति. बहुपुं ख्याति. नौ ख्याति ख्यातः ख्यान्ति. दिस् इस् अ लट्लकार. सार्वधातुके ख्या प्रकथने इत्येव धातुः.
what we have decided now, the khyai adesha is kshadi, whereas the original dhatu kya is not kshadi. It has originally yakara. Therefore, if we are using the dhatu, the latlakara of the dhatu, bahupum khyati vadati ityarthe, bahupum kulam khyati iti yadi prayogaha, atra rutvam bhavati va iti prashnaha. Because here khya ityasti khakaraha amparakaha, yakara is This is not kshadi, therefore you cannot prevent rutva saying yatva is asiddha. Now do we have rutva here? Bhavaha pumamsaha asmin kule bahupum khyati ityatra rutvam syat iti chet bhavati ityeva uttaram. Okay. So urah prabhritishu pum shabdasya ekavachanantasya pathat na iha kap. Tatra kashchana prashnaha bahupum iti bhavati va. Yatohi urah prabhritibhyah kap iti samasantah asti bahuvrihau. In a bahuvrihi samasa, if you have the pums shabda, then there is ka as samasanta added compulsorily. Okay. For example, veeraha puman yasya saha veera pumskaha iti rupam bhavati. Nityam ka iti pratyayah bhavati pums shabdasya bahuvrihi samase. Ka iti samasanta pratyayah urah prabhritibhyah kap ityanena. तथा सति बहुपुम इति कथम बहुपुंस्कः इति भवेत् किल इति प्रश्नः उरः प्रभृतिषु पुं शब्दस्य एकवचनान्तस्य एव पाठात् पुमान् इत्येव पठ्यते उरः प्रभृति गणे अतः यत्र एकवचनान्तः पुंस् शब्दः तत्रैव कप् यथा वीरः पुमान् यस्य तत् इति कृते वीरपुंस्कम् इति भवति अथवा एकः पुमान् यस्य तत् इत्यर्थे एकपुंस्कम् यत्र एकवचनान्तः पुंस् शब्दः तत्रैव कप् समासान्तः अत्र बहवः पुमांसः इत्यस्ति इत्यतः कप् नित्यं न भवति. So the urah prabhritibhyah kap will not operate here. So we can have a pratipadika bahupum. Bahupum khyati. Sarvadhatuke cha khyate prayoga nirbadha eva. And in the sarvadhatuka latlakara you can have the original dhatu khya prakathane. So since it is not kshadi, there should be rutva here. Bahavaha pumamsaha asmin kule bahupum khyati ityatra rutvam syat iti ched ishtapattihi. Yes, there is rutva here. In this case you will have bahupums khyati or bahupums khyati. Like pums kokilaha or pums kokilaha, you will have two forms. Samhitayaha avivakshayam tu rutvam na. So if there is samhita, there is rutva followed by the other karyas. If there is no samhita, then rutvam nasti. Bahupum khyati ityapi sadhuhu. Yattu pracha khyadhatau neti kechit iti uktam. Now in the Prakriya Kaumudi, he says khyadhatau na. Umakkhayyam pare will not apply when followed by khyadhatu iti kechit. So kechit khyadhatau na iti vadanti iti uktam. Tatra yadi khyayadeshe ityarthaha tarhi kechit iti anuchitam. Now the Dikshitar uses the Vartika khyayadeshe na. So instead of that, the older Grantha says khyadhatau neti kechit. So some people consider rutva to not be there when followed by khyadhatu. Tatra yadi khyayadeshe ityarthaha tarhi kechit iti anuchitam. Now khyadhatau na iti kechit iti yaduktam tat na sadhu. Yatohi khyadhatau parataha rutvam ishyate. So if it is khyadhatu, we want rutva. Ataha khyadhatau na iti na sadhu. Khyay adeshe na ityarthe yadi saha khyadhatau na iti uktavan. If he intended to say khyayadeshe na, tarhi kechit iti anuchitam. It is not kechit. Nobody wants rutva when followed by khyayadesha. Kechirityevana sarvesham mate khyayadeshe pare rutvam na bhavati. Sarvesham mate khyadhatau pare rutvam bhavati. So if it is khyadhatu, we have rutva. If it is khyayadesha, we don't have rutva. So khyadhatau neti kechit is wrong.
स्वतन्त्रे धातौ चेत् तर्हि सार्वधातुकविषये अपि निषेधः स्यात् न च इष्टापत्तिः निर्मूलत्वात्. So this statement itself is wrong. Khyadhatau neti kechit is wrong, because if he meant the dhatu itself, then in sarvadhatuka vishaya nishedha is not desired. Okay, so khyadhatau na is wrong. If he meant khyayadeshe na bhavati iti yadi tasya vivaksha, tarhi kechit iti na vaktavyam. Sarvesham matepi khyayadeshe pare rutvam na bhavati. अतः ख्याधातौ नेति केचित् इति अनुचितं, ख्यायादेशे न इत्येव वक्तव्यम्. Any questions? So please go home and read up the arguments once on everything that he makes with regard to pumkhyanam. First thing, does the chakshing dhatu have khyayadesha here or not is one question. Second thing, once we do khyayadesha, should we do rutva or not? We don't do rutva because the adesha is kshadi and yatva is asiddha. Now how do we know that adesha is kshadi? What are the uses of the adesha being kshadi is one thing. And the next thing, what about the kya prakathane, the independent dhatu? What happens when we use the independent dhatu? Where do we use the dhatu? We use it only in sarvadhatukas. And what happens when we use the dhatu bahupum khyati? We do have rutva. Ataha swatantra dhatoho prayoge rutvam bhavati, adesha vishaye rutvam na bhavati iti siddhantaha. Any questions? ध्यायन् ध्यायं परं ब्रह्म स्मारं स्मारं गुरोर्गिरः सिद्धान्त कौमुदी व्याख्यां कुर्मः प्रौढमनोरमाम्. धन्यवादाः.